ओं गुरुब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। ओं नमो भगवते पूर्णानन्दाय। ओं नमो भगवते सदानन्दाय। ओं नमो भगवते ओंकारानन्दाय। ओं नमो भगवते नित्यानन्दाय नमो नमः। ओं ह्रीं श्रीं हिरण्यवर्णां हरिणीं सुवर्णरजितस्रजां चन्द्रां हिरण्मयीं लक्ष्मीजातवेदो ममावः। ताम् आवाह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्मयीं विन्देयं गामस्वं पुरुषाणहम्। अश्वपूर्वां रथमध्यां हस्तिनाथप्रबोधिनीं श्रियं देवी मुपह्वये श्रीर्मा देवी जुषताम्। कांसोऽस्मितां हिरण्यप्राकारां माध्वां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिपोह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदुषा जुष्टामुदारं ताम पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽधिबिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायश्च माह्य बाह्य अलक्ष्मीः। ॐ श्रीं श्रीगङ्गालम्मदेवतायै नमः। ॐ श्रीं ह्रीं गङ्गालम्मदेवतायै नमः। उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन्मूर्तिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम्। अभूतिमसामूर्धिं च सर्वान्निर्नुद्ध मे। गृहतां गन्धद्वारां दुरादर्शां नित्यपुष्टां करीशिनीम् ईश्वरीगां सर्वभूतानां तामिपोह्वये श्रियं मनसः काममाकूतिं वाचः सत्यमसीमहि। पशूनां रूपमन्नस्य मयश्रीः श्रीतां यशः कर्धमेवा प्रजाभूता मयि सम्भव कर्धम। श्रियं वासय मे कुम्ले मातरं पद्ममालिनीं निजदेवीं मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीजातवेदो ममावः। ताम् आवाह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्मयीं प्रभूतं गावो दास्योऽस्यान् विन्धेयं पुरुषाणहम्। ॐ महालक्ष्मी च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। ॐ नारायणाय विद्महे पुष्पबाणाय धीमहि तन्नो अनङ्गः प्रचोदयात्। ॐ श्रीगङ्गालम्मदेवतायै नमः। ॐ श्रीगङ्गालम्मदेवतायै नमः। ॐ स्नानान्तरम् आचमनीयं समर्पयामि। वस्त्रार्धं पुष्पं पूजयामि। उत्तरीयार्धं पुष्पं पूजयामि। उपवीतार्धं पुष्पाणि पूजयामि। अलङ्करणार्थं पुष्पं पूजयामि। आभरणार्थं पुष्पं पूजयामि। ॐ ह्रीं श्रीं गङ्गालम्मदेवतायै नमः। ॐ ह्रीं श्रीं गङ्गालम्मदेवतायै नमः। ॐ ह्रीं श्रीं गङ्गालम्मदेवतायै नमः। ॐ श्रीं गङ्गालम्मदेवतायै नमः। ॐ श्रीं ह्रीं गङ्गालम्मदेवतायै नमः। ॐ ह्रीं श्रीं गङ्गालम्मदेवतायै नमः। ॐ ह्रीं श्रीं गङ्गालम्मदेवतायै नमः। ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गा प्रचोदयात्।
ఓం నమః మహాకాళీ బ్రహ్మ విష్ణు శివాత్మికాం త్రికాలజ్ఞానసంపన్నాం నమామి భువనేశ్వరీ. ఓం తత్పురుషాయ విద్మహే మహాదేవాయ ధీమహి తన్నో రుద్రః ప్రచోదయాత్. ఓం సర్వేశ్వరాయ విద్మహే శూలహస్తాయ ధీమహి తన్నో రుద్రః ప్రచోదయాత్. ఓం నమః శివాయ. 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 హర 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 మహాదేవ శంభో శంకర.